अथ समन्तभद्र आचार्य देव विरचितं स्वयंभूस्तोत्रम्। स्वयंभुवा भूतहितेन भूतले समञ्जसज्ञानविभूतिचक्षुषा विराजितं येन विधुन्वतातमः क्षपाकरेणेव गुणोत्करैकरैः प्रजापतिर्यः प्रथमं जिजीविषुः शशासकृष्यादिषु कर्मसु प्रजः प्रबुद्धतत्त्वः पुनरद्भुतोदयो ममत्वतो निर्विविदे विदाम्बरः विहाय यः सागरवारिवाससं वधूमिवेमां वसुधावधूं सतीं मुमुक्षुरिक्ष्वाकुकुलादिरात्मवान् प्रभुः प्रवव्राज सहिष्णुरच्युतः स्वदोषमूलं स्वसमाधितेजसा निनाय यो निर्दयभस्मसात्क्रियां जगादतत्त्वं जगतेऽर्थिनेञ्जसा बभूव च ब्रह्मपदामृतेश्वरः स विश्वचक्षुर्वृषभोर्चितः सतां समग्रविद्यात्मवपुर्निरञ्जनः पुनातु चेतो ममनाभिनन्दनो जिनोजितक्षुल्लकवादिशासनः। ॐ ह्रीं श्रीं देवाधिदेव वृषभनाथ जिनेन्द्राय नमो नमः। यस्य प्रभावात् त्रिदिवच्छुतस्य क्रीडास्वपीक्षीवमुखारविन्दः अजेयशक्तिर्भुवि बन्धुवर्गश्चकारनामाजित इत्यबन्ध्यम् अद्यापि यस्याजितशासनस्य सतां प्रणेतुः प्रतिमङ्गलार्थं प्रगृह्यते नाम परं पवित्रं स्वसिद्धिकामेन जनेन लोके यः प्रादुरासीत् प्रभुशक्तिभूम्ना भव्याशयालीनकलङ्कशान्त्यै महामुनिर्मुक्तघनोपदेहो यथारविन्दाभ्युदयाय भास्वान् येन प्रणीतं पृथुधर्मतीर्थं ज्येष्ठं जनः प्राप्य जयन्ति दुःखं गाङ्गं हृदं चन्दनपङ्कशीतं गजप्रवेका इव घर्मतप्तः स ब्रह्मनिष्ठः सममित्रशत्रुर्विद्याविनिर्वान्तकषाय दोषः लब्धात्मलक्ष्मी रजितो जितात्मा जिनश्रियं मे भगवान् विधत्ताम्। ॐ ह्रीं श्रीं देवाधिदेव अजितनाथ जिनेन्द्राय नमो नमः। त्वं शम्भवः सम्भवतर्षरोगैः सन्तप्यमानस्य जनस्य लोके आसीरिहाकस्मिक एव वैद्यो यथा नाथरुजां प्रशान्त्यै अनित्यमत्राणमहं क्रियाभिः प्रसक्तमिथ्याध्यवसाय दोषम् इदं जगज्जन्मजरान्तकार्तं निरञ्जनां शान्तिमजीगमस्त्वं शतहृदोन्मेषचलं हि सौख्यं तृष्णामयाप्यायनमात्रहेतुः तृष्णाभिवृद्धिश्च तपत्यजस्रं तापस्तदायासयतीत्यवादिः बन्धश्च मोक्षश्च तयोश्च हेतुर्बद्धश्च मुक्तश्च फलं च मुक्तिः स्याद्वादिनो नाथ तवैव युक्तं नैकान्तदृष्टेस्त्वमतोऽसि शास्ता शक्रोऽप्यशक्तस्तव पुण्यकीर्तेः स्तुत्यां प्रवृत्तः किमु मादृशोऽज्ञः तथापि भक्त्या स्तुतपादपद्मो ममार्यदेयः शिवतातिमुच्चैः। ॐ ह्रीं श्रीं देवाधिदेव शम्भवनाथ जिनेन्द्राय नमो नमः।
गुणाभिनन्दादभिनन्दनो भवान् दयावधुं क्षान्तिसखीमशिश्रियत् समाधितन्त्रस्तदुपोपपत्तये द्वयेन नैर्घ्रन्त्यगुणेन चायुजत् अचेतने तत्कृतबन्धजेऽपि च ममेदमित्याभिनिवेशिकग्रहात् प्रभङ्गुरे स्थावरनिश्चयेन च क्षतं जगत्तत्त्वमजिग्रहद्भवान् क्षुधादिदुःखप्रतिकारतः स्थितिर्न चेन्द्रियार्थप्रभवाल्पसौख्यतः ततो गुणो नास्ति च देहदेहिनो रीतीदमित्थं भगवान् व्यजिज्ञपत् जनोति लोलोऽप्यनुबन्धदोषतो भयादकार्येष्विह न प्रवर्तते इहाप्यमुत्राप्यनुबन्धदोषवित् कथं सुखे संशजतीति चाब्रवीत् स चानुबन्धोऽस्य जनस्य तापकृत् तृषोऽभिवृद्धिः सुखतो न च स्थितिः इति प्रभो लोकहितं यतो मतं ततो भवानेव गतिः सतां मतः। ॐ ह्रीं श्रीं देवाधिदेव अभिनन्दननाथ जिनेन्द्राय नमो नमः। अन्वर्थसंज्ञः सुमतिर्मुनिस्त्वं स्वयं मतम् येन सुयुक्तिनीतं यतश्च शेषेषु mateषु नास्ति सर्वक्रियाकारकतत्त्वसिद्धिः अनेकमेकं च तदेव तत्त्वं भेदान्वयज्ञानमिदं हि सत्यं मृषोपचारोऽन्यतरस्य लोपे तच्छेषलोपोऽपि ततोऽनुपाख्यं सतः कथञ्चित् तदसत्त्वशक्तिः खेनास्ति पुष्पं तरुषु प्रसिद्धं सर्वस्वभावच्युतमप्रमाणं स्ववाग्विरुद्धं तव दृष्टितोऽन्यत् न सर्वथा नित्यमुदेत्यपैति न च क्रियाकारकमत्र युक्तं नैवासतो जन्म सतो न नाशो दीपस्तमः पुद्गलभावतोऽस्ति विधिर्निषेधश्च कथञ्चिदिष्टौ विवक्षया मुख्यगुणव्यवस्था इति प्रणीतिः सुमतेस्तवेयं मतिप्रवेकः स्तुवतोऽस्तु नाथ। ॐ ह्रीं श्रीं देवाधिदेव सुमतिनाथ जिनेन्द्राय नमो नमः। पद्मप्रभः पद्मपलाशिलेशः पद्मालया लिङ्गितचारुमूर्तिः बभौ भवान् भव्यपयोरुहानां पद्माकराणामिव पद्मबन्धुः बभार पद्मां च सरस्वतीं च भवान् पुरस्तात् प्रतिमुक्तिलक्ष्म्यः सरस्वतीमेव समग्रशोभां सर्वज्ञलक्ष्मीं ज्वलितां विमुक्तः शरीररश्मिप्रसरः प्रभोस्ते बालार्करश्मिच्छविरालिलेप नरामराकीर्णसभां प्रभावच्छैलस्य पद्माभमने स्वसानुं नभस्थलं पल्लवयन्निव त्वं सहस्रपत्राम्बुजगर्भचारैः पादाम्बुजैः पातितमारदर्पो भूमौ प्रजानां विजहर्तभूत्यै गुणाम्बुधैर्विप्रुषमप्यजस्रं नाखण्डलः स्तोतुमलं तवर्षिः प्रागेव मादृक्किमुतातिभक्तिर्मां बालमालापयतीदमित्थम्। ॐ ह्रीं श्रीं देवाधिदेव पद्मप्रभजिनेन्द्राय नमो नमः। स्वास्थ्यं यदात्यन्तिकमेष पुंसां स्वार्थो न भोगः परिभङ्गुरात्मा तृषोऽनुषङ्गान्न च तापशान्ति रीतीदमाख्यात् भगवान् सुपार्श्वः अजङ्गमं जङ्गमनेययन्त्रं यथा तथा जीवधृतं शरीरं बीभत्सुपूतीक्षयितापकं च स्नेहो वृथा त्रेतिहितं त्वमाख्यः अलङ्घ्य शक्तिर्भवितव्यतेयं
हेतुद्वयाविष्कृतकार्यलिङ्गा अनीश्वरो जन्तुरहं क्रियार्थः संहत्यकारेष्विति साध्ववादिः बिभेति मृत्योर्न ततोऽस्ति मोक्षो नित्यं शिवं वाञ्छति नास्य लाभः तथापि बालो भयकामवशो वृथा स्वयं तप्यत इत्यवादिः सर्वस्य तत्त्वस्य भवान् प्रमाता मातेव बालस्य हितानुशास्ता गुणावलोकस्य जनस्य नेता मयापि भक्त्या परिणूयसेद्य ॐ ह्रीं श्रीं देवाधिदेव सुपार्श्वनाथ जिनेन्द्राय नमो नमः। चन्द्रप्रभं चन्द्रमरीचिगौरं चन्द्रं द्वितीयं जगतीव कान्तं वन्देऽभिवन्द्यं महतां ऋषीन्द्रं जिनं जितस्वान्तकषायबन्धं यस्याङ्गलक्ष्मीपरिवेशभिन्नं तमस्तमोरेरिव रश्मिभिन्नं ननाशबाह्यं बहुमानसं च ध्यानप्रदीपातिशयेन भिन्नं स्वपक्षसंस्थित्यमदावलिप्ता वाक्सीहनादैर्विमदा बभूः प्रवादिनो यस्य मदार्द्रगण्डा गजा यथा केसरिनो निनादैः यः सर्वलोके परमेष्ठितायः पदं बभूवाद्भुतकर्मतेजः अनन्तधामाक्षरविश्वचक्षुः समन्तदुःखक्षयशासनश्च स चन्द्रमा भव्यकुमुद्वतीनां विपन्नदोषाभ्रकलङ्कलेपः व्याकोशवाङ्न्यायमयूखमालः भूयात्पवित्रो भगवान् मनो मे। ॐ ह्रीं श्रीं देवाधिदेव चन्द्रप्रभजिनेन्द्राय नमो नमः। एकान्तदृष्टिप्रतिषेधितत्वं प्रमाणसिद्धं तत्स्वभावं त्वया प्रणीतं सुविधे स्वधाम्ना नैतत्समालीढपदं त्वदन्यः तदेव च स्यान्न तदेव च स्यात् तथा प्रतीतेस्तव तत्कथञ्चित् नात्यन्तमन्यत्वमनन्यता च विधेर्निषेधस्य च शून्यदोषात् नित्यं तदेवेदमिति प्रतीतेर्न नित्यमन्यत् प्रतिपत्तिसिद्धेः न तद्विरुद्धं बहिरन्तरङ्ग निमित्तनैमित्तिकयोगतस्ते अनेकमेकं च पदस्य वाच्यं वृक्षा इति प्रत्ययवत्प्रकृत्या आकाङ्क्षिणः स्यादिति वै निपातो गुणानपेक्षे नियमेपवादः गुणप्रधानार्थमिदं हि वाक्यं जिनस्य ते तद्विषतामपथ्यं ततोऽभिवन्द्यं जगदीश्वराणां ममापि साधोस्तव पादपद्मम्। ॐ ह्रीं श्रीं देवाधिदेव सुविधिनाथ जिनेन्द्राय नमो नमः। न शीतलाश्चन्दनचन्द्ररश्मयो न गाङ्गमम्भो न च हारयष्टयः यथा मुनेस्ते नघवाक्यरश्मयः शमाम्बुगर्भः शिशिराविपश्चितां सुखाभिलाषानलदाहमूर्छितं मनो निजं ज्ञानमयामृताम्बुभिः व्यदिध्यपस्त्वं विशदाहमोहितं यथाभिषग्मन्त्रगुणैः स्वविग्रहं स्वजीविते कामसुखे च तृष्णया दिवाश्रमार्ता निशिशेरते प्रजाः त्वमार्यनक्तं दिवमप्रमत्तवा न जागरेवात्मविशुद्धवर्त्मनि अपत्यवित्तोत्तरलोकतृष्णया तपस्विनः केचन कर्म कुर्वते भवान् पुनर्जन्मजराजिहासया त्रयीं प्रवृत्तिं समधीरवारुणत् त्वमुत्तमज्योतिरजः क्व निर्वृतः क्व ते परे बुद्धिलवोद्धवक्षतः ततः सभावनापरैर्बुधप्रवेकैर्जिनशीतलेड्यसे। ॐ ह्रीं श्रीं देवाधिदेव
श्री शीतलनाथ जिनेन्द्राय नमो नमः। श्रेयांजिनः श्रेयसि वर्त्मनीमः, श्रेयः प्रजः शासदजेयवाक्यः। भवांश्च कासे भुवनत्रयेऽस्मिन्, नीको यथा वीतघनो विवस्वान्। विधिर्विषक्तप्रतिषेधरूपः, प्रमाणमत्रान्यतरत्प्रधानम्। गुणोपरो मुख्यनियामहेतुर्नयः सदृष्टान्तसमर्थनस्ते। विवक्षितो मुख्य इति शतेन्यो, गुणो विवक्षोऽनिरात्मकस्ते। तथारिमित्रानुभयादिशक्तिर्द्वयावधिः कार्यकरं हि वस्तु। दृष्टान्तसिद्धा उभयोर्विवादे, साध्यं प्रसिद्धेन्न तु तादृगस्ति। यत्सर्वथैकान्तनियामि दृष्टं, त्वदीयदृष्टिर्विभवत्यशेषे। एकान्तदृष्टिप्रतिषेधसिद्धिर्न्यायेषुभिर्मोहरिपुं निरस्य। असि स्म कैवल्यविभूतिसम्राट्, ततस्त्वमर्हन्नसि मेस्तवार्हः। ॐ ह्रीं श्रीं देवाधिदेव श्रेयांशनाथ जिनेन्द्राय नमो नमः। शिवासु पूज्योऽभ्युदयक्रियासु, त्वं वासु पूज्यस्त्रिदशेन्द्रपूज्यः। मयापि पूज्योऽल्पधिया मुनीन्द्र, दीपार्चिषा किं तपनो न पूज्यः। न पूजयार्थस्त्वयि वीतरागे, न निन्दया नाथ विवान्तवैरे। तथापि ते पुण्यगुणस्मृतिर्नः, पुनातु चित्तं दुरिताञ्जनेभ्यः। पूज्यं जिनं त्वार्चयतो जनस्य, सावद्यलेशो बहुपुण्यराशौ। दोषाय नालं कनिकाविशस्य, न दूषिका शीतशिवाम्बुराशौ। यद्वस्तु बाह्यं गुणदोषसूतेर्निमित्तमभ्यन्तरमूलहेतुः, अध्यात्मवृत्तस्य तदङ्गभूतमभ्यन्तरं केवलमप्यलं ते। बाह्येतरोपाधिसमग्रतेयं, कार्येषु ते द्रव्यगतः स्वभावः। नैवान्यथा मोक्षविधिश्च पुंसां, तेनाभिवन्द्यस्त्वं ऋषिर्बुधानाम्। ॐ ह्रीं श्रीं देवाधिदेव बालयति वासुपूज्य जिनेन्द्राय नमो नमः। य एव नित्यक्षणिकादयो नया, मिथोनपेक्षः स्वपरप्रणाशिनः। त एव तत्त्वं विमलस्य ते मुनेः, परस्परेक्षः स्वपरोपकारिणः। यथैकशः कारकमर्थसिद्धये, समीक्षशेषं स्वसहायकारकम्। तथैव सामान्यविशेषमातृका, नयास्तवेष्टा गुणमुख्यकल्पतः। परस्परेक्षान्वयभेदलिङ्गतः, प्रसिद्धसामान्यविशेषयोस्तव। समग्रतास्ति स्वपरावभासकं, यथा प्रमाणं भुवि बुद्धिलक्षणं। विशेष्यवाच्यस्य विशेषणं वचो, यतो विशेष्यं विनियम्यते च यत्। तयोश्च सामान्यमतिप्रसज्यते, विवक्षितात् स्यादिति तेऽन्यवर्जनम्। नयास्तव स्यात्पदसत्यलाञ्छिता, रसोपविद्धा इव लोहधातवः। भवन्त्यभिप्रेतगुणा यतस्ततो, भवन्तमार्याः प्रणता हितैषिणः। ॐ ह्रीं श्रीं देवाधिदेव श्री विमलनाथ जिनेन्द्राय नमो नमः। अनन्तदोषाशयविग्रहो ग्रहो, विषङ्वान्मोहमयश्चिरं हृदि। यतो जितस्तत्त्वरुचौ प्रसीदता, त्वया ततो भूर्भगवानन्तचित्। कषाय नाम्नां द्विषतां प्रमाथिना, मशेषयन्नाम भवान् शेषवित्। विशोषणं मन्मथ दुर्मदामयं, समाधिभैषज्यगुणैर्व्यलीनयत्।
परिश्रमाम्बोर्भयवीचिमालिनी त्वया स्वतृष्णा सरिदार्यशोषिता असङ्गघर्मार्कगभस्ति तेजसा परं ततो निर्वृतिधाम तावकम् सुहृत्त्वयि श्रीसुभगत्वमश्नुते द्विषंस्त्वयि प्रत्ययवत्प्रलीयते भवानुदासीनतमस्तयोरपि प्रभो परं चित्रमिदं तवेहितं त्वमीदृशस्तादृश इत्ययं मम प्रलापलेशोऽल्पमतेर्महामुने अशेषमाहात्म्यमनिरयन्नपि शिवाय संस्पर्श इवामृताम्बुधेः ॐ ह्रीं श्रीं देवाधिदेव अनन्तनाथ जिनेन्द्राय नमो नमः। धर्मतीर्थमनघं प्रवर्तयन् धर्म इत्यनुमतः सतां भवान् कर्मकक्षमदहत्तपोऽग्निभिः शर्म शाश्वतमवाप शङ्करः देवमानवनिकाय सत्तमये रेजिषे परिवृतो वृतो बुधैः तारका परिवृतोऽति पुष्कलो व्योमनीव शशलाञ्छनो मलः प्रातिहार्यविभवः परिष्कृतो देहतोऽपि विरतो भवानभूत् मोक्षमार्गमशीषन्नरामरान् नापि शासनफलैषणातुरः कायवाक्यमनसां प्रवृत्तयो न भवंस्तव मुनेश्चिकीर्षया न समीक्ष भवतः प्रवृत्तयो धीरतावकमचिन्त्यमेहितम् मानुषीं प्रकृतिमभ्यतीतवान् देवतास्वपि च देवतायतः तेन नाथ परमासि देवता श्रेयसे जिनवृष प्रसीद नः। ॐ ह्रीं श्रीं देवाधिदेव धर्मनाथ जिनेन्द्राय नमो नमः। विधाय रक्षां परतः प्रजानां राजा चिरं यो प्रतिमप्रतापः व्यधात् पुरस्तात् स्वत एव शान्तिर्मुनिर्दयामूर्तिरिवाह शान्तिं चक्रेण यः शत्रुभयङ्करेण जित्वा नृपः सर्वनरेन्द्रचक्रम् समाधिचक्रेण पुनर्जिगाय महोदयो दुर्जयमोहचक्रम् राजश्रिया राजसुराजसिंहो रराजयो राजसुभोगतन्त्रः आर्हन्त्यलक्ष्म्या पुनरात्मतन्त्रो देवासुरोदारसभेरराज यस्मिन्नभूद्राजनिराजचक्रम् मुनोदयादीधिति धर्मचक्रम् पूज्ये मुहुः प्राञ्जलिदेवचक्रम् ध्यानोन्मुखे ध्वंसीकृतान्तचक्रम् स्वदोषशान्त्या विहितात्मशान्तिः शान्तेर्विधाता शरणं गतानां भूयाद्भवक्लेशभयोपशान्त्यै शान्तिर्जिनो मे भगवान् शरण्यः। ॐ ह्रीं श्रीं देवाधिदेव शान्तिनाथ जिनेन्द्राय नमो नमः। कुण्ठो प्रभृत्यखिलसत्त्वदयैकतानः कुण्ठोर्जिनोज्वरजरामरणोपशान्त्यै त्वं धर्मचक्रमिह वर्तयसि स्म भूत्यै भूत्वा पुराक्षितिपतीश्वरचक्रपाणिः तृष्णार्चिषः परिदहन्ति न शान्तिरासा मिष्टेन्द्रियार्थविभवः परिवृद्धिरेव स्थित्यैव कायपरितापहरं निमित्त मिथ्यात्मवान् विषयसौख्यपराङ्मुखो भूत् बाह्यं तपः
परमदुश्चरमाचरन्स्त्व माध्यात्मिकस्य तपसः परिबृंहणार्थं ध्यानं निरस्य कलुषद्वयमुत्तरस्मिन् ध्यानद्वयेव वृत्तिशेतिशयोपपन्ने हुत्वा स्वकर्मकटुक प्रकृतिश्च तस्रो रत्नत्रयातिशयतेजसि जातवीर्यः बभ्राजिषे सकलवेदविधेर्विनेता व्यभ्रे यथा वियति दीप्तरुचिर्विवस्वान् यस्मान्मुनीन्द्र तव लोकपितामहाद्या विद्या विभूतिकनिकामपि नाप्नुवन्ति तस्मात् भवन्तमजमप्रतिमेयमार्यः स्तुत्यं स्तुवन्ति सुधियः स्वहितैकतानः। ॐ ह्रीं श्रीं देवाधिदेव कुंथुनाथ जिनेन्द्राय नमो नमः। गुणस्तोकं सदुल्लङ्घ्य तद्बहुत्व कथास्तुतिः आनन्त्यात्ते गुणा वक्तु आयत्यां च तदात्वे च दुःखयोनिर्दुरुत्तरा तृष्णा नदी त्वयोत्तीर्णा विद्यानावा विविक्तया अन्तकः क्रन्दको नृणां जन्मज्वरसखः सदा त्वामन्तकान्तकं प्राप्य व्यावृत्तः कामकारतः भूषावेशायुधत्यागी विद्यादमदया परं रूपमेव तवाचष्टेत् सर्वदोषविनिग्रहं समन्ततोङ्गभासां ते परिवेशेन भूयसा तमोबाह्यमपाकीर्ण मध्यात्मं ध्यानतेजसा सर्वज्ञज्योतिषोद्भूतस्तावको महिमोदयः कं न कुर्यात् प्रणम्रं ते सत्वं नाथ सचेतनं तव वागमृतं श्रीमत् सर्वभाषा स्वभावकं प्रीणयत्यमृतं यद्वत् प्राणिनो व्यापि संसदि अनेकान्तात्मदृष्टिस्ते सती शून्यो विपर्ययः ततः सर्वं मृषोक्तं स्यात् तदयुक्तं स्वघाततः ये परस्खलितोन्निद्राः स्वदोषेभनिमेलिनः तपस्विनस्ते किं कुर्यु रपात्रं त्वन्मतश्रियः ते तं स्वघास्तिनं दोषं शमीकर्तुमनीश्वराः त्वद्विषः स्वहनो बालास् तत्त्वा वक्तव्यतांश्रिताः सदेकनित्यवक्तव्यास् तद्विपक्षाश्च एनयाः सर्वथेति प्रदुष्यन्ति पुष्यन्ति स्यादिति हते सर्वथा नियमत्यागी यथा दृष्टमपेक्षकः शाच्छब्दस्तावके न्याये नान्येषामात्मविद्विषाम् अनेकान्तोऽप्यनेकान्तः प्रमाणनयसाधनः अनेकान्तः प्रमाणात्ते तदेकान्तोऽर्पितान्नयात् इति निरुपमयुक्तशासनः प्रियहितयोगगुणानुशासनः अर्जुनदमतीर्थनायकस्त्वमिव सतां प्रतिबोधनायकः मतिगुणविभवानुरूपतस्त्वैवरदागमदृष्टिरूपतः गुणकृशमपि किञ्चनोदितं मम भवताद्दुरितासनोदितम्। ॐ ह्रीं श्रीं देवाधिदेव अर्हनाथ जिनेन्द्राय नमो नमः। यस्य महर्षे सकलपदार्थ प्रत्यवबोधः समजनि साक्षात् सामरमर्त्यं जगदपि सर्वं प्राञ्जलिभूत्वा प्रणिपतति स्म यस्य च मूर्तिः कनकमयीव स्वस्फुरदाभाकृतपरिवेशा वागपि तत्त्वं कथयितु कामा स्यात्पदपूर्वारमयति साधून् यस्य पुरस्ताद्विगलितमाना न प्रतितीर्थ्या भुवि विवदन्ते
भूरपि रम्या प्रतिपदमासि जातविकोशाम्बुजमृदुहासा यस्य समन्ताज्जिनशिशिरांशुः शिष्यकसाधु ग्रहविभोभूत् तीर्थमपि स्वं जननसमुद्रत्रासितसत्त्वोत्तरणपथोग्रम् यस्य च शुक्लं परमतपोऽग्निर्ध्यानमनन्तं दुरितमदाक्षीत् तं जिनसिंहं कृतकरणीयं मल्लिमशल्यमशरणमितोऽस्मि। ॐ ह्रीं श्रीं देवाधिदेव बालयति मल्लिनाथ जिनेन्द्राय नमो नमः। अधिगतमुनिसुव्रतस्थितिर्मुनिवृषभो मुनिसुव्रतो नघः मुनिपरिषदि निर्बभौ भवा नुडुपरिषत्परिवीतसोमवत् परिणतशिखिकण्ठरागया कृतमदनिग्रहविग्रहाभया तव जिनतपसः प्रसूतया ग्रहपरिवेशरुचेव शोभितं शशिरुचिशुचिशुक्ललोहितं सुरभितरं विरजोनिजं वपुः तव शिवमतिविस्मयं यते यदपि च वाङ्मनसीयमीहितं स्थितिजनननिरोधलक्षणं चरमचरं च जगत्प्रतीक्षणम् इति जिनसकलज्ञलाञ्छनं वचनमिदं वदताम्बरस्य ते दुरितमलकलङ्कमष्टकं निरुपमयोगबलेन निर्दहन् अभवदभौ सौख्यवान् भवान् भवतु ममापि भवोपशान्तये। ॐ ह्रीं श्रीं देवाधिदेव मुनिसुव्रतनाथ जिनेन्द्राय नमो नमः। स्तुतिः स्तोतुः साधुः कुशलपरिणामाय सतदा भवेन्मा वा स्तुत्यः फलमपि ततस्तस्य च सतः किमेवं स्वाधिन्यास् जगति सुलभे श्रायसपथे स्तुयान्नत्वा विद्वान् सततमभिपूज्यं नमिजिनम् त्वया धीमन् ब्रह्म प्रणिधिमनसा जन्मनिगलं समूलं निर्भिन्नं त्वमसि विदुषां मोक्षपदवी त्वयि ज्ञानज्योतिर्विभवकिरणैर्भाति भगवन् न भुवन् खद्योता इव शुचिरवावन्यमतयः विधेयं वार्यं चानुभयमुभयं मिश्रमपि तद् विशेषः प्रत्येकं नियमविषयैश्चापरिमितः सदान्योन्यापेक्षः सकलभुवनज्येष्ठगुरुणा त्वया गीतं तत्त्वं बहुनय विवक्षेतरवशात् अहिंसा भूतानां जगति विदितं ब्रह्म परमं न सा तत्रारम्भोऽस्त्यनुरपि च यत्राश्रमविधौ ततस्तत्सिद्ध्यर्थं परमकरुणो ग्रन्थमुभयं भवानेवात्याक्षेन्न च विकृतवेषोपधिरतः वपुर्भूषावेश व्यवधिरहितं शान्तकरणम् यतस्ते सञ्चष्टे स्मरशरविषातङ्कविजयं विना भीमहे शस्त्रे हृदयहृदयामर्षविलयं ततस्त्वं निर्मोहः शरणमसि नः शान्तिनिलयः। ॐ ह्रीं श्रीं देवाधिदेव नमिनाथ जिनेन्द्राय नमो नमः। भगवान् ऋषिः परमयोगदहनहुतकल्मषेन्धनः ज्ञानविपुलकिरणः सकलं प्रतिबुद्ध्यबुद्धकमलायते क्षण हरिवंशकेतुरनवद्यविनयदमतीर्थनायकः
शीलजलधिरभो विभवस्त्वमरिष्टनेमिजिनकुञ्जरोजरः त्रिदशेन्द्रमौलिमणिरत्नकिरणविसरूपचुम्बितं पादयुगलममलं भवतो विकसत्कुशेशयदलारुणोदरम् नखचन्द्ररश्मिकवचातिरुचिरशिखराङ्गुलिस्थलम् स्वार्थनियतमनसः सुधियः प्रणमन्ति मन्त्रमुखरामहर्षयः द्युतिमद्रथाङ्गरविबिम्बकिरणजटिलांशुमण्डलः नीलजलदजलराशिवपुः सह बन्धुभिर्गरुडकेतुरीश्वरः हलभृच्छते स्वजनभक्तिमुदितहृदयौ जनेश्वरौ धर्मविनयरसिकौ सुतरां चरणारविन्दयुगलं प्रणेमतुः ककुदं भुवः कचरयोषिदुषितशिखरैरलङ्कृतः मेघपटलपरिवीततटस्तव लक्षणानि लिखितानि वज्रिणा वहतीति तीर्थं ऋषिभिश्च सततमभिगम्यतेऽद्य च प्रीतिविततहृदयः परितो भृशमूर्जयन्त इति विश्रुतोऽचलः बहिरन्तरप्युभयथा च करणमविघाति नार्थकृत् नाथयुगपदखिलं च सदा त्वमिदं तलामलकवद्विवेदिथ अत एव ते बुधनुतस्य चरितगुणमद्भुतोदयम् न्यायविहितमवधार्य जिने त्वयि सुप्रसन्नमनसः स्थिता वयम् ॐ ह्रीं श्रीं देवाधिदेव बालयति नेमिनाथ जिनेन्द्राय नमो नमः तहि सधनुस्तडिद्गुणैः प्रकीर्णभीमाशनिवायुवृष्टिभिः बलाहकैर्वैरिवशैरुपद्रुतो महामनायो न च चालयो गतः बृहत्फणामण्डलमण्डपेनयं स्फुरत्तडित्पिङ्गरुचोपसर्गिनम् जुगूहनागोधरणोधराधरं विरागसन्ध्यातडिदम्बुदो यथा स्वयोगनिस्त्र्यंशनिशातधारया निशात्ययो दुर्जयमोहविद्विषम् अवापदार्हन्त्यमचिन्त्यमद्भुतं त्रिलोकपूजातिशयास्पदं पदम् यमीश्वरं वीक्ष्य विधूतकल्मषं तपोधनास्तेऽपि तथा बुभूषवः वनौकसः स्वश्रमवन्ध्यबुद्ध्यः शमोपदेशं शरणं प्रपेदिरे स सत्यविद्यातपसां प्रणायकः समग्रधीरुग्रकुलाम्बरांशुमान् मया सदा पार्श्वजिनः प्रणम्यते विलीनमिथ्यापथदृष्टिविभ्रमः ॐ ह्रीं श्रीं देवाधिदेव बालयति पार्श्वनाथ जिनेन्द्राय नमो नमः कीर्त्या भुवि भासितया वीरत्वं गुणसमुच्छ्रया भासितया भासोडुसभासितया सोमैव व्योम्निकुन्दशोभासितया तव जिनशासनविभवो जयति कलावपि गुणानुशासनविभवः दोषकशासनविभवः स्तुवन्ति चैनं प्रभाकृशासनविभवः अन्वद्यः स्याद्वादस्तव दृष्टेष्टाविरोधतः स्याद्वादः इतरो न स्याद्वादः सद्वितयविरोधान्मुनीश्वरा स्याद्वादः त्वमसि सुरासुरमहितो ग्रन्थिकसत्त्वाशय प्रणामामहितः लोकत्रयपरमहितो नावर्णज्योतिरुज्ज्वलद्धामहितः सभ्यानामभिरुचितं
दधासि गुणभूषणं श्रिया चारुचितं मग्नं स्वस्यां रुचितं जयसि च मृगलाञ्छनं स्वकान्त्या रुचितं त्वं जिनगतमदमायस्तव भावानां मुमुक्षुकामदमायः श्रेयान् श्रीमदमायस्त्वया समादेशि सप्रयामदमायः गिरिभित्यवदानवतः श्रीमतैव दन्तिनः श्रवद्दानवतः तव शमवादानवतो गतमूर्जितमपगतप्रमादानवतः बहुगुणसम्पदसकलं परमतमपि मधुरवचनविन्यासकलं नयभक्त्यवतं सकलं तव देवमतं समन्तभद्रं सकलम् ॐ ह्रीं श्रीं देवाधिदेव बालयति सन्मतिनाथ जिनेन्द्राय नमो नमः। ॐ ह्रीं श्रीं देवाधिदेव वृषभादिवीरान्त चतुर्विंशति तीर्थङ्करेभ्यो नमो नमः। ॐ ह्रूं आचार्य भगवान् समन्तभद्र महामुनीन्द्राय नमो नमः। नमो नमः। हमारे चैनल पे पहली बार वीडियो देखने वाले वीडियो को लाइक कीजिए, सब्सक्राइब कीजिए, बेल आइकन बटन को ऑल पर क्लिक करके हमारे वीडियो को अपने सभी परिजनों के साथ शेयर कीजिए।